कल्याणम् आरोग्यं धनसम्पदः शत्रुबुद्धिर्विनाशाय दीपज्योतिर्नमोऽस्तु ते। शुभं करोति कल्याणम् आरोग्यं धनसम्पदः शत्रुबुद्धिविनाशाय दीपज्योति नमोऽस्तु ते। दीपज्योति परब्रह्म दीपज्योति जनार्दनः दीपो हरति पापानि सन्ध्यादीपं नमोऽस्तु ते। दीपज्योति परब्रह्म दीपज्योति जनार्दनः दीपो हरति पापानि सन्ध्यादीपं नमोऽस्तु ते। शुभं करोति कल्याणम् आरोग्यं धनसम्पदः शत्रुबुद्धिर्विनाशाय दीपज्योतिर्नमोऽस्तु ते। शुभं करोति कल्याणम् आरोग्यं धनसम्पदः शत्रुबुद्धिविनाशाय दीपज्योति नमोऽस्तु ते। दीपज्योति परब्रह्म दीपज्योति जनार्दनः दीपो हरति पापानि सन्ध्यादीपं नमोऽस्तु ते। दीपज्योति परब्रह्म दीपज्योति जनार्दनः दीपो हरति पापानि सन्ध्यादीपं नमोऽस्तु ते। शुभं करोति कल्याणम् आरोग्यं धनसम्पदः शत्रुबुद्धिर्विनाशाय दीपज्योतिर्नमोऽस्तु ते। शुभं करोति कल्याणम् आरोग्यं धनसम्पदः शत्रुबुद्धिविनाशाय दीपज्योति नमोऽस्तु ते। दीपज्योति परब्रह्म दीपज्योति जनार्दनः दीपो हरति पापानि सन्ध्यादीपं नमोऽस्तु ते। दीपज्योति परब्रह्म दीपज्योति जनार्दनः दीपो हरति पापानि सन्ध्यादीपं नमोऽस्तु ते। शुभं करोति कल्याणम् आरोग्यं धनसम्पदः शत्रुबुद्धिर्विनाशाय दीपज्योतिर्नमोऽस्तु ते। शुभं करोति कल्याणम् आरोग्यं धनसम्पदः शत्रुबुद्धिविनाशाय दीपज्योति नमोऽस्तु ते। दीपज्योति परब्रह्म दीपज्योति जनार्दनः दीपो हरति पापानि सन्ध्यादीपं नमोऽस्तु ते। दीपज्योति परब्रह्म दीपज्योति जनार्दनः दीपो हरति पापानि सन्ध्यादीपं नमोऽस्तु ते। शुभं करोति कल्याणम् आरोग्यं धनसम्पदः शत्रुबुद्धिर्विनाशाय दीपज्योतिर्नमोऽस्तु ते। शुभं करोति कल्याणम् आरोग्यं धनसम्पदः शत्रुबुद्धिविनाशाय दीपज्योति नमोऽस्तु ते। दीपज्योति परब्रह्म दीपज्योति जनार्दनः दीपो हरति पापानि सन्ध्यादीपं नमोऽस्तु ते। दीपज्योति परब्रह्म दीपज्योति जनार्दनः दीपो हरति पापानि सन्ध्यादीपं नमोऽस्तु ते। शुभं करोति कल्याणम् आरोग्यं धनसम्पदः शत्रुबुद्धिर्विनाशाय दीपज्योतिर्नमोऽस्तु ते। शुभं करोति कल्याणम् आरोग्यं धनसम्पदः शत्रुबुद्धिविनाशाय दीपज्योति नमोऽस्तु ते। दीपज्योति परब्रह्म दीपज्योति जनार्दनः दीपो हरति पापानि सन्ध्यादीपं नमोऽस्तु ते। दीपज्योति परब्रह्म
धनसम्पदः शत्रुबुद्धिर्विनाशाय दीपज्योतिर्नमोऽस्तु ते शुभं करोति कल्याणम् आरोग्यं धनसम्पदः शत्रुबुद्धिविनाशाय दीपज्योति नमोऽस्तु ते दीपज्योति परब्रह्म दीपज्योति जनार्दनः दीपो हरति पापानि सन्ध्यादीपं नमोऽस्तु ते दीपज्योति परब्रह्म दीपज्योति जनार्दनः दीपो हरति पापानि सन्ध्यादीपं नमोऽस्तु ते शुभं करोति कल्याणम् आरोग्यं धनसम्पदः शत्रुबुद्धिर्विनाशाय दीपज्योतिर्नमोऽस्तु ते शुभं करोति कल्याणम् आरोग्यं धनसम्पदः शत्रुबुद्धिविनाशाय दीपज्योति नमोऽस्तु ते दीपज्योति परब्रह्म दीपज्योति जनार्दनः दीपो हरति पापानि सन्ध्यादीपं नमोऽस्तु ते दीपज्योति परब्रह्म दीपज्योति जनार्दनः दीपो हरति पापानि सन्ध्यादीपं नमोऽस्तु ते शुभं करोति कल्याणम् आरोग्यं धनसम्पदः शत्रुबुद्धिर्विनाशाय दीपज्योतिर्नमोऽस्तु ते शुभं करोति कल्याणम्